दिव्याद चैव गात्रेषु छिन्नतन्वानमाशुकैः सच्छिन्नतन्वा विरतो हताश्वो हतसारथिः अभ्यधावदतां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगानभुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पादनृपनन्दन ततो जग्राह शूलं स गोपादरुणलोचनः चिक्षेप च ततस्तस्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरनिबिम्बदिगम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधा तेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम गजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिका द्रुतं हुङ्काराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि साक्षिरत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान् नागान्महीङ्गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् समुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालस्य निपातितः देवी क्रुद्धा गता पातैश्चूर्णयामास चोद्धतम् बाष्कलं बिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुम् त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी विडालस्यासि नाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम् एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेन स्वरूपेण त्रासयामास ताङ्गनान् कांस्यतुण्डप्रहारेण कुलक्षेपैस्तथापरान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांसितपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्
क्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुश्चां शिक्षेप जननाद च वेगभ्रमणविक्षुण्णा महीतस्य व्यशीर्यत लाङ्गूलेनाहतश्चाब्धिः प्लावयामास सर्वतः दुरशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्धनाः श्वासानिलास्ताः शतशो निपेतुर्नवसोचलाः इति क्रोधसमात्मातमापतन्तं महासुरम् दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपाशं तं बबन्धमहासुरम् तत्याजमाहिषं रूपं सोऽपि बद्धो महामृदे ततः सिंहो भवत्सद्यो यावत् तस्याम्बिका शिरः छिनन्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं च कर्षजगज्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरम् ततः क्रुद्धा जगन्माता चण्डिका पादमुत्तमम् पपौ पुनः पुनश्चैव जहासारुणलोचना ननन्दचासुरस्सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् परितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तं मदोद्धूतमुखरागाकुलाक्षरम् देव्युवाच गज्ज गज्ज क्षणं मूढमधु यावत् पिबाम्यहम् मया त्वय्यतेत्रैव गज्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततो वाहाकृतं सर्वं दैत्यसैन्यं न नाशतत् प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टुमुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नृशाकरो गणाः ॐ सत्या सन्तु यजमानस्य कामाः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणतास्मताम् साङ्गायै सायुधायै सपरिवारायै
किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु दिव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणाभिदोषैर्नज्ञायते हरिहरादिभिरप्यपार सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्तमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु महेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतुश्चायते त्वमत एव जनैः स्वदा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसे सुनियतेन्द्रियतत्परारैः मोक्षादिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी श्रद्धात्मिका सुविमलर्घ्यजुषां निदानमुद्गीतरम्यपदपाठपदां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिता किल शास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारि हृदयैककृतादिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रकृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालमुद्यच्च शाङ्खसदृशश्च वियन्न सद्यः प्राणान् मुमोच महिषस्तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवि प्रसीद परमा भवती भवाय सद्यो विनाशयसि को भवती कुलानि विज्ञातमेतदधुनैव यतस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निवृतात्मजभृत्यदारा येषां सदाभ्युदयता भवति प्रसन्ना धन्यानि देवि सकलानि सदैव कर्माणि प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रये विफलदाननुदेवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्तैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि तात्त्वधन्या सर्वोपकारकरणाय सदाग्रचित्ता येभिर्हदैर्जगदुपैति सुखं तदैते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरान् विषुयत्प्रविनोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि निशस्त्रभूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुखण्डयोग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तदैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिष्वविप्रकटितयदया त्वयेतम् येनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिपुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं विगुणाशनेन त्रातं त्वया समरमूर्धनि देवि हत्वा नीतादिवं रिपुगणा भयमप्यपासमस्माकमुन्नतसुरारिभवं नमस्ते।
दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तदेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि दैरक्षास्मां सदा भुवम् खड्गशूलगदादीनि यानि शास्त्राणि देम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिर्वाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैः स्तुतूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच प्रियतां त्रिदशा सर्वे यतस्मत्तो विवाञ्छितम् देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी संस्मृता त्वं नो हिंसेता परमापदः यश्च मत्यस्वदैरेभिः स्वां स्तोष्यत्यमानने तस्य वित्तर्विविधैर्ददाति सम्पदाम् वृद्धये स्वप्रसन्ना त्वं भवेता सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतो ते तदात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ रथया सन्तु यजमानस्य कामाः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणतात्मताम् कान्तायै सायुधायै सपरिवारायै सर्वात्मिकायै त्रिवर्णात्मिकायै शक्तिलक्ष्म्यै नमः। पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् कौबेरमतयाम्यं च चक्राते वरुणस्य च तावेव पवनद्धिं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः कृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां तयास्माकं वरो दत्तो यथा वत्सु सदाखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणतास्मताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै
तं नमः अतिसौम्यातिरौद्रायै नकास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेष्टविधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः सुतासुरै पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिवन्तु चापदः या साम्प्रतं चोद्धतदैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च श्रुता
कोशाद्यस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा ताभ्यास्ते श्रीमहाराज भासयन्ती हिमाचलम् दैवतादृक्क्वचिद्रूपं दृष्टं केनचिदुत्तमम् ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वरः श्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशस्विषा सा तु तिष्ठति दैत्येन्द्र तां भवां द्रष्टुमर्हति यानि रत्नानि मनयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भाति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः विमानं हंस संयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतविहानीतं यदासीत् वेदसोद्भुतम् निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् चक्रं ते वारुणं गेहे काञ्चनस्सा वितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिजानाम शक्तिरीशत्वया हृता पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याभिजाताश्च समस्ता रत्नजातयः वर्णिरपि ददौ तुभ्यमग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्यावृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः सतः चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाप्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी तां ततः प्राह श्लक्ष्णं मधुरया गिरा दूत उवाच देवि दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन तत्सकाशमिहागतः अव्याहताग्नः सर्वासु यः सदा देवयोनिषु निर्जिताखिलनैजारिसयनाशु मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाश्यामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च कृत्वा देवेन्द्रवाहनम् क्षीरोदमतनोद्भूतमश्वरत्नं ममामरैः उच्चैश्रवससङ्गं तत्प्रतिलभ्यसमर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रजेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतान् त्वां देवि लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् मां माममानुजं वापि निशुम्भमुरुविक्रमम् भजत्वं चञ्चलापाङ्गि रत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तथा देवी गम्भीरान्तस्मिता जगौ दुर्गा
शुम्भो निशुम्भश्चापि तादृशः किं तत्र यत्प्रतिज्ञातं मिथ्यातः क्रियते कथम् श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किङ्किरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मयिमं त्वं देवि ब्रूहि महाग्रतः त्रैलोक्ये कः पुमांसिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानवैयुधि तिष्ठन्ति सम्मुखे देवि किं पुनः स्त्रीत्वमेकिका इन्द्राद्याः सकला देवास्तस्तुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीत्रयास्यसि सम्मुखम् सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः एषा कर्षण निर्धूतगौरवामागमिष्यसि देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चापि वीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्यं गच्छ मयोक्तं ते यदेतत् सर्वमादृतः तदा तक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत् ॐ तत्यासंयमानस्य कामाः नमो देवे महादेव्यै सकलन्नमः नमः प्रकृत्यै भद्रायै नियता प्रणता स्मताम् सायुधायै सायुधायै सपरिवारायै सर्वात्मिकायै विष्णुमाया वित्रयोविंशति देवतायै नमः ऋषिरुवाच इत्याकर्ण्यवचो देव्या सदूतो मर्षपूरितः समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट्टतः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनम् हे धूम्रलोचनाशुत्वं ससैन्यपरिवारितः तामानय बलादृष्टां देशाकर्षणविह्वलां तत्परित्राणतः कश्चित् यदिवोत्तिष्ठते परः स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतश्शस्यासहस्राणामसुराणां धृतययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थिताम् जगादोर्षैत्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भक्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वलाम् देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहम् ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्मसाचकाराम्बिका ततः अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसायकैः तीक्ष्णैः तथा शक्तिपरश्वतैः ततो धृतसखकोपात् कृत्वा नादं सुभैरवम् पपादासुरसेनायां सिंहो देव्या स्ववाहनः काञ्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चादरेणान्यान् स जगान महासुरान् केषाञ्चित् पाटयामास नखैर्घोषाणि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्न बाहुशिरसः कृतास्तेन तथा
शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासितरास्तथान्येतत्समीपगाः ततः कोपं चकारोच्चैरम्बिका तानरीं प्रति कोपेन चास्या वदनं मषीवर्णमभूत्तदा भ्रुकुटीकुटिलात्तस्या ललाटपलकाद्युतम् कालीकरालवदनाभिनिष्क्रान्तासि पाशिनी विचित्रकट्वाङ्गधरा नरमाला विभूषणा वीपिचर्मपरिधाना शुष्कमांसातिभैरवा अतिविस्तारवदना समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगैरतं सारथिना सह निक्षिप्य वक्त्रे दशरैः शर्वयं यतिभैरवम् एकं जग्राह केशेषु ग्रीवायामनचापरम् पादेनाक्रम्य चैवान्यमुरसान्यमपोदयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राहरुषा दशनैर्मतितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममर्था भक्षयच्चान्यानन्यां शाताडयत्तदा हसिनानि हता केचित् केचित् कट्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तदा क्षणेन तद्बलं सर्वमसुराणां निपातितम् दृष्ट्वा चण्डो विदुद्रावतां कालीमतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्रैः सहस्रशः तानि चक्राण्यनेकानि विशमानानि तन्मुखम् बहुर्यथार्कबिम्बानि सुबहूनि गणोदरम् ततो जहासातिरुषा भीमं भैरवनादिनी कालीकमौ सा खड्गाभिहतं वृषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितम् मुण्डं च सुमहावीर्यं दिशो भेजे मयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासमिश्रमभ्येतचण्डिकाम् मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी
षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्वीर्यां दुःस्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि गौणानां निर्गच्छन्तु ममाज्ञया कालकालौ वृथा मौर्या कालकेया सदासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् जास्वनैर्पूरयामास धरणीगगनान्तरम् ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत् तदनन्तरे भूपविनाशाय सुरद्विषाम् भवाया नरसिंहानाम् अतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैः चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनम् तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी वृषारूढा त्रिशूलधारिणी महाहिमलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा शार्ङ्गखड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साभ्याययौ तत्र वाराहिं बिभ्रति परिवृतस्ताभिरीशानो देवशक्तिभिः अन्यन्तामसुरा शीघ्रं मम प्रीत्याह चण्डिकाम् ततो देवी शरीरात्सु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाहधूम्रजटिलमीशानमपराजिता दूरत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावधिगर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवा सन्तु हरिर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत बलाबले पादतले भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तुमच्छिवाप्तिषिते नमः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् ततः साध्यातिमागता तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातं महासुराः अमर्षापूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथमदेवाग्रे शरशक्तिरिति वृष्टिभिः ववर्षुरुद्धतामर्षा कमण्डलुजलाक्षेपहतवीर्यान्नतौजसः ब्रह्माणि चाकरोच्छत्रून् येन येन स्मदापति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जयान कौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलिशवाकेन शतशो दैत्यदानवाः ये दुर्विदारिता पृथ्व्यां रुधिरौकप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः
दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो कुलिशेनाहतस्यासु बहुशुश्रावशोणितम् समुद्रस्तु स्थलो योधा सद्रूपा सत्पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः तेषापि युयुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरज्जुग्रशस्त्रपातादिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यथा बवाह रक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जगान कौमारी वाराही च तदासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् तथापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृभो भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मत्स्यस्त्रपादसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीक्षत्वं वक्त्रेणानेन वेगिना पक्षयन्ती चरणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणः स्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतम् मुखेन कालीय जगृहे रक्तबीजस्य शोणितम् ततो सा वाजगानाद कथया तत्र चण्डिका न चास्यावेदनां चक्रे कदा पादोटिकामपि तस्याः तस्य देहात् बहुशुश्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीक्षति मुखे समुद्गता संगसमाहतः नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमधुरमहापुस्त्रिरसानृप तेषां मातृगणो जातो ननत्ता शृण्वतोत्तरः ॐ सत्यासन्तु यजमानस्य कामाः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै वज्रायै नियता प्रणता स्मताम् साङ्गायै सायुधायै सपरिवारायै सर्वात्मिकायै अष्टमातृका सहितायै रक्ताख्यै नमः राजोवाच विचित्रविलमाख्यातं भगवान् भवतामः देव्या चरितमाहात्म्यं रक्तबीजवदाश्रितम् भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिर्वाच चकार कोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् चण्डिकां गोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतो
स्वरो घोरोचितमानवनीपते सम्प्राप्य चेतनामार्तकार्मुकः आजगान शरैर्देवीं कालीं केसरिणं तथा पुनश्च कृत्वा बाहूनामयुतं धर्मेश्वरः चक्रायुधेन विधिश्चादयामास चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गातिनाशिनी चिच्छेदतानि चक्राणि शूलहस्तं समायान्तं निशुम्भमरार्दनम् हृदिविभ्रातशूलेन वेगा विद्येन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निःसृतो परः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वरवर्ततः शिरश्चिच्छेद खड्गेन ततो निराकृताः माहेश्वरी त्रिशूलेन भिन्ना वेदुस्तथा परे वाराही तुण्डकादेन केचिच्चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाकृताः वज्रेण चैन्द्रीहस्ताग्रविमुक्तेन तथा परे केचिद्विनेषु ससुरा केचिन्नष्टा महाभवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः सर्वात्मिकायै वाग्भवती दृश्यात्रे श्रीमहाकाल्यै नमः। ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलाबले पातुष्ये त्वं मातुर्ये गर्वमावह अन्यासां बलमाश्रित्य युध्यसे यातिमानिनी देव्युवाच अहं विभूत्या बहुविधरूपैर्यासिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिरुवाच ततः प्रवृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणम् शरवर्षैः शस्त्रैः सदास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूय सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुमुचे यान्यताम्बिका भवन्त छिन्नेदनुषितैक्येन्द्रस्तथा शक्तिमता ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत्तदा देवीं दैत्यानामनिवेश्वरः तस्यापतत एवाशु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः शिरैर्बाणैः शर्मचार्ककरामलम् अदाश्वस्तदा दैत्यच्छिन्नतन्वा विसारदिः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेद महीतले सदैत्यराजसहसा पुनरेव ततोत्थितः उत्पत्य च प्रकृत्योच्चै देवीं गगनमासितः तत्रापि सा निराधारा युयुधेन चण्डिका नियुद्धं के तथा दैत्यश्चण्डिका च परस्परम् चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकम् ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पाद्य भ्रामयामास चिक्षेप धरणीतले सक्षिप्तो धरणीं प्राप्य
मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधने ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवापनिर्मलं चापवन्नवः उत्पादमेकासोताये प्रागासंस्ते शमय्ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्रपातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगुः अपादयं सदैवान्ये ननु दुष्टाप्सरो गणाः बहुपुण्यस्तदा वादाः सुप्रभुः दिवाकरः जज्वलुश्चाग्नयश्च साङ्गायै सायुधायै सपरिवारायै सर्वात्मिकायै सिंहवाहिन्यै त्रिशूलपाशधारिण्यै नमः। ऋषिरुवाच देव्याः ते तत्र महासुरेन्द्रे सेनासुरावह्नि पुरोगमास्ताम् कात्यायनी दुष्टुपुरिष्वलाभाद्विकासि वक्त्राब्जविकासिताशाः देवी प्रसन्नाति हरे प्रसीद त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्या समस्ता सर्वेऽपि वेदा श्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमम्बयैतत्काले स्तुतिस्तव्यपरापरोक्तिः सर्वभूताय सा देवी सर्वमुक्तिप्रदायिनी त्वं सुधा सुदयेका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते गौरि नारायणि नमोऽस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनाथ परित्राणपरायणे सर्वस्यापि हरे देवि नारायणि नमोऽस्तुते हंसयुक्तविमानस्ते ब्रह्माणि रूपधारिणि कौशाम्बहक्षरिते देवि नारायणि नमोऽस्तुते त्रिशूलचन्द्राहितरे महावृषभवाहिनि नारायणि नमोऽस्तुते गृहीतोग्रमहाचक्रे तं श्रोतृतवसुन्धरे वराहरूपिणि शिवे नारायणि नमोऽस्तुते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृतप्राणहरे चैन्द्रि नारायणि नमोऽस्तुते शिवदूती स्वरूपेण हत दैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते दंष्ट्राकराळ तामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तुते ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीते भद्रकाली नमोऽस्तुते हिनस्थितैत्यतेजांसि स्वनेनापूर्यया जगत् सा गण्डा
यत्कदनं त्वयाद्यधर्मद्विषां देवि महासुराणां रूपैरनेकैः बहुलात्ममूर्तिं कृत्वाम्बिके तत्र करोति कान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाक्येषु वाक्येषु च आत्मरम्या मम त्वगर्गेति महान्धकारे विभ्रामयत्येतदतीव विश्वम् रक्षांसि यत्रोऽत्र विशाश्च नागा यत्रारयो दस्युबलानि यत्र दावानलो पापानि सर्वजगतां प्रशमं नयाशु उत्पादपाकजनितां श्रमहोपसर्गान् प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणि त्रैलोक्यवासिनामीके लोकानां वरदा भव देवी उवाच वरदाहं सुरगणापरं यन्मनसेच्छत तं ऋणत्वं प्रयच्छामि जगतामुपकारकम् देवाऊचुः सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी सम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तां सुदानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाढिनी कुसुमोपमाः ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्या मनावृष्ट्या मनमसि मुनिभिः संस्तुता भूमौ सम्भविष्यन्ति शाकम्भरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरम् दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां प्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानं प्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा ऋणाग्रस्त्रैलोके महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा नमो देव्यै महादेव्यै शिवायै शरदं नमः नमः प्रकृत्यै भद्रायै नियतां प्रणतास्मतां साङ्गायै सायुधायै सपरिवारायै सर्वात्मिकायै सर्वनारायण्यै नमः। देवी उवाच येभिः स्तवैश्च मां नित्यं स्तोष्यते यः समाहितः तस्याहं सत्यामहमान्यमुत्तमम् न येषां दुष्कृतं किञ्चित् दुष्कृतोऽपि न चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम् शत्रुतो न भयं तस्य तस्युतो वा न राजतः न शस्त्रानलतो यौगात् कदाचित् सम्भविष्यति तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्तेनं हितत् उपसर्गानशेषां सुमहामारी समुद्भवान् तदा त्रिविधमुत्पादं माहात्म्यं शमय जानता जानता वा विबलिपूजां तथा कृतां
शरत्काले महापूजा क्रियते या च वार्षिकी तस्यामैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधा विनिर्मुक्तो धनधान्यसुधान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च शृणुयान् मम उपसर्गाशनं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च दुर्दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणां बलहानिकरं परम् रक्षो भूतपिशाचानां पठनादेव नाशनम् सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम् हरति पापानि तथा रोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिवर्हणम् तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः ब्रह्मणा च कृतास्तासु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि गावाग्निपरिवारितः दस्युभिर्वावृतः संग्रामे वृषदारुणे सर्वाबाधासु घोरासु वेदनाव्यर्थितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणः सदा दुरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरदीयत तेऽपि देवानिरातङ्का स्वाधिकाराण्य एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूमजगतः परिपालनम् तयैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टा वृद्धिं प्रयच्छति व्याप्तं तयैतत् सकलं ब्रह्माण्डं मरुदेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मी कन्दु यजमानस्य कामाः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणता स्मताम् साङ्गायै सायुधायै सपरिवारायै सर्वात्मिकायै श्रीबाला त्रिपुरसुन्दर्यै ऋषिर्वाच एतद्देकविदं भूमदेवी माहात्म्यमुत्तमम् एवं प्रभावा शरणं परमेश्वरी आराधिता सैव नृणां भोगः स्वर्गापवर्गता मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरतः सनराधिपः प्रणिपत्य महाभागं तं ऋषिं निर्विण्णोति ममत्वेन राज्यापहरणेन च जगत्
शिष्यो महामुने संदर्शनार्थमम्बाया नदीकुलिन संस्थितः स च वैश्यस्तपस्ते ते देवी सूक्तं परं जपन् तौ तस्तं समाराधयतो स्त्रिभिर्वर्षैर्गणात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देव्युवाच यत्प्रार्थ्यते त्वया भूपत्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत् मार्कण्डेय उवाच ततो बभ्रे नृपो राज्यमभिभ्रंशन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानम् सम्प्राप्य जन्मदेवाद्विवस्वतः सावर्णिको नाम मधुर्भवान् भुवि भविष्यति वैश्यवर्यत्वया यश्च वरोऽस्मत्तो विवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति गत्वा तयोर्देवी यथा विलसितं वरम् बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियर्षभः नमः नमः प्रकृत्यै भद्रायै नियतां प्रणतास्मतां तां गायै सायुधायै सपरिवारायै सर्वात्मिकायै श्रीमहात्रिपुरसुन्दर्यै श्रीविद्यायै नमः। कटिनी शूलिनी घोरा कटिनी चक्रिणी तथा शङ्किनी चापिनी बाणभुषुण्डी परिधायुधा हृदयाय नमः। शूलेन वाहिनो देवी पाहि खड्गेन चाम्बिके घण्टा विचरन्तिके यानि चात्यन्तघोराणि तैरक्षास्मां तथा भुवम् कवचायहुं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः नेत्रत्रयाय भूषणे सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते वैद्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तुते अस्याय पठ भूर्भुवः सुरतो विदित्विमोघः ज्ञानं विद्युद्दामसमप्रभा मृगपतिस्कन्धस्थिता हम आकाशात्मने पुष्पं कल्पयामि यं वायुरात्मने धूपं कल्पयामि रं अग्न्यात्मने दीपं कल्पयामि वं अमृतात्मने अमृतं कल्पयामि सं सर्वात्मने सहस्रोपचारान् समर्पयामि।
ऐं हृदयाय नमः। क्लीं शिरसे स्वाहा। क्लीं शिवाय वषट्। चामुण्डायै कवचाय हुं। विच्छे नेत्रत्रयाय वौषट्। ऐं ह्रीं क्लीं चामुण्डायै विच्छे हस्ताय फट्। ॐ यावस्तौ सविते हरौ कमलयो हन्तुं मधुं कैटभम्। अक्षस्रस्परशुण्डलेषु पुलिशं पद्मं दशुष्पुण्डिकाम्। दण्डं शक्तिमसिं च चर्मजलजं गङ्गां सुराभाजनम्। शूलं पाशसुदर्शने च ददतीं हस्तैः प्रसन्नाननाम्। सेवे सैरिवमर्दिनीं महालक्ष्मीं सरोजस्थिताम्। गङ्गाशूलबलानि शङ्खमुसले चक्रं धनुस्सायकम्। हस्ताभ्ये ददतीं कणान्तविलसच्छीतां सुतुल्यप्रभाम्। गौरीदेहसमुद्भवां त्रिजगदामाधारभूतां महापूर्वामत्र सरस्वती समर्पयामि। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियतां प्रणतास्मताम्। रौद्रायै नमो नित्यायै गौर्यै रात्रै नमो नमः। ज्योत्स्नायै चेन्दुरूपिण्यै सुगायै सततं नमः। कल्याण्यै प्रणतां हृद्यै सिद्ध्यै कुर्मो नमो नमः। नैऋत्यै भूभृतां लक्ष्म्यै सर्वाण्यै ते नमो नमः। दुर्गायै दुर्गकारायै सारायै सर्वकारिण्यै ख्यात्यै करैव या देवी सर्वभूतेषु चेतनै च विलीयते। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। भूतेषु लक्ष्मीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता।
सुरेश्वरी यत्पूजितं मया देवि परिपूर्णं तदस्तु मे अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुराः सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीमनुकम्प्य मां प्रीत्या प्रसीद परमेश्वरी गुह्यातिगुह्यभोक्त्री त्वं कृपानास्मत्कृतं जपम् सिद्धिर्भवतु मे देवि त्वत्प्रसादात् सुरेश्वरी श्रीदुर्गार्पणमस्तु। It was a truly amazing performance. As a group, you excelled yourself today. It did not sound like you were chanting for the first time. To get to a certain level, you have accomplished within 1 year. That's a fact. And a lot of credit goes to Swami. He has also trained so many students, and there's no difference in the chanting. The singing was tremendous, and the satisfaction and joy that you get out of a group chant when everything is syncing together, that is so amazing, is it not? Did anyone feel tired? Do you know that you have been chanting for 3 hours straight? Each one of them was spot on. Overall, honestly, it was a brilliant performance. Anybody listening to it would not say this is your first rendition. Obviously, there are few amongst you who have put in a lot of effort. They can take it to another level. Those of you today who chanted and felt they were missing a few things here and there would have been inspired by the others who covered up for you. So you have to pull up your socks and fill those places. Let it fall apart. All credit to you. I can confidently say, not only Satachandi, not only Sahastra Chandi, our team, we are going to Ayudha Chandi. I can see it. I can see it in front of my eyes. What do you think, Swami? Yeah. It is Pratyaksham in front of my eyes that we are going to do it. You guys are going to do it. Superb. I would once again suggest give yourself a round of applause. Well done. Such confidence, such assurance shows the amount of time you have put into practice. More and more, it will become truly enjoyable. I am very, very proud of you. I am very, very proud that you guys have produced this performance, and a big round of applause for Swami also for the great work he is doing. Amazing work. Amazing work. So as a team, what we can achieve is very clear. The future is bright, and by seeing you chant on YouTube, I can tell you how many people are going to be inspired. Ma'am, can you please get up? Yourself from Ottawa. Yes. Words. I'm at a loss for words. Brilliant. Brilliant.
That is dedication, that is love for Devi Mahatmyam, and it all felt one. So far, I think you have been watching online, but today you are live in the class, and there's no difference. Correct? Beautiful. Round of applause for Balakshmi. Well done. I'm very happy. I'm very proud. I'm very satisfied. It's like when a mother is going to deliver and she delivers, more nervous than you. I was itself created pressure. So good job. Well done. Excellent. So we'll now conclude with a brief final puja and we are done. Now people are wondering, what about the Rahasyam chapters? Sri Vinod Pant is doing it on all of your behalf. Quietly, even as you are enjoying your chant, the end of the chant, he is continuing to complete. Om Dum Durgayai Namaha Upamagrapayami. Om Dum Durgayai Namaha Deepam Sandarshayami. Om Dum Durgayai Namaha Naivedyam Karpuram. Om Katyayanaaya Vidmahe Kanyakumari Dhimahi Tanno Durga Prachodayat. Om Durgaye Namaha Karpurniranjanam Sandarshayami Raksha Rakshan Dharayami. Om Durgaye Namaha. Om. Give flowers to everyone. I think you can give flowers to everyone. अब दे दो सबको थोड़ा सा. ये भी ले लो. Yeah. And all of you can come and offer Veda Mantrokta Pushpanjali. Okay. Om Chata Vedase Sunava Vaso Mamarati Yato Nidahati Vedaha Sana Parshadati Durgani Vishwaname Vasindam Duritanyagni Tam Agnivarnan Tapasa Jwalantim Vairochanim Karma Phaleshu Jushtam Durgan Devi Gum Sharanamaham Vedasindunanavaduritaati parshi Agne atrivan manasa dridhano asmakam bodhya vitatanunam Pradanajidakum sahamanam ugram agnigum huveva paramassadhasaate Sanah parshadati durgani vishwakshamaddevo adiduritadyagni Pragnoshi kamidhyo adhareshu sanachahotanamyasya satsim Swanshane tanavam vipraya swasmabhyam cha saubhagamaya jasva Gopirjushtamayusho nishitantavendra vishnoranusancharema Nagasya prishthamavi samvasano vaishnavim loka ihamadayantam Kadyayanaya vidmahe kanyakumari dhimahi Tanno Durga prachodayat. Om Durgaye Namaha.
Mantrapushpanjalin samarpayami. Om Dum Durgayai Namaha. Rajopacharan samarpayami. Om Dum Durgayai Namaha. Suvarnapushpalakshinam samarpayami. Om Dum Durgayai Namaha. Sarvopacharan samarpayami. Om Dum Durgayai Namaha. Om Dum Durgayai Namaha. Anaya Puja Sri Durga Devi Priyantam. Sri Durga Devi Prasada Siddhirastu. Who has been throughout with us and supporting us. So round of applause for Ravina. And finally, my wife Gayatri. I think she has been a great support throughout. So where are you? Yeah. Can you raise your hand? Yeah. Okay, that's Gayatri. Round of applause for Gayatri. Who has been supporting me, through the years with the classes and with ensuring that all the students are well looked after, right? Because they get beaten up, and after getting beaten up, they get fed. So Gayatri has done a fabulous job, and honestly, classes are not possible without her support. And my daughter too, though she is not very visible, but her silent support is always there. And she always says, "Father, keep doing your thing. You enjoy what you're doing. Keep doing it." So, a lot of thanks to my daughter, and not surprisingly named Durga. So, thanks.